ओम ज्ञानाय स्वाहा ओम ब्राह्मणे स्वाहा श्री वरमहालक्ष्मी देवताभ्यो नमः। महानिवेदं समर्पयामि महाप्रणिवेदं नारिकेलनिवेदं समर्पयामि महाप्रण काश्मीरनिवेदं समर्पयामि हरिद्राजनं समर्पयामि सर्वमङ्गलपुत्री पूजां समर्पयामि निवेदनं मध्यपानीयं समर्पयामि हस्तप्रक्षालनं मुखप्रक्षालनं पादप्रक्षालनं समर्पयामि निवेदनान्तरं कर्पूरनीराजम् ओम साज्यं द्रवत्संवेक्तं भक्तिनायोजितं मया गृहणं मङ्गलं देवं त्रैलोक्यमिरावः भक्तादेवं प्रयच्छामि देवाय परमात्मने इति नीराजनं समर्पयामि। ॐ राजाधिराजाय प्रहस्तवाहिने नमः वयं वै श्रवणाय कोमहे तमे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो धातो कुबेराय वैश्रवणाय महाराजाय नमः। ओम श्री वरमहालक्ष्मी देवताभ्यो नमः। इति आनन्दकर्पूरनीराजनीराजमध्यमध्यपानीयं समर्पयामि। राजोपचार भक्तोपचार दैवोपचार पूजां करिष्यामि। प्रदक्षिणनमस्कारान् पूर्वक्षत्रिस्वमात्। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम प्रदक्षिणनमस्कारान् यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणे। पापोऽहं पापकर्माणां पापात्मा पापसम्भवान् त्राहि मां कृपया देवा शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दनः। इति आत्मरक्षणनमस्कारान् समर्पयामि। मंत्रहीनं मंत्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनः यद्विष्णं मया कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेषु नारायणे सर्वं श्रीकृष्णार्पणमस्तु। श्री वरमहालक्ष्मी देवता जनं पूजां करिष्यामि। కూర్చోమట్లే ఇది పెట్టి ఇక్కడ పెట్టుకో దగ్గర పెట్టుకో ఆయన कमलाये नमः। द्वारबन्धं पूजयामि। द्वारबन्ध दानिकी पूज చేస్తున్నారన్నమాట పూలు అక్షంతలు అన్ని వేసుకుంటారు। कमलाय नमः। प्रथमग्रन्थिं पूजयामि। रमाये नमः। द्वितीयग्रन्थिं पूजयामि। लोकमात्रे नमः। तृतीयग्रन्थिं पूजयामि। तृतीयग्रन्थिं पूजयामि। विश्वजनन्यै नमः। चतुर्थीग्रन्थिं पूजयामि। महालक्ष्माय नमः। पञ्चमग्रन्थिं पूजयामि। क्षीराब्धितनाय नमः। षष्ठीग्रन्थिं पूजयामि। विश्वसाक्षिण्यै नमः। सप्तमग्रन्थिं पूजयामि। चन्द्रसहोदर्यै नमः।